श्री व्यंकटेश स्तोत्र। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम सोडपुत्रप्रिय शांतो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम सोडपुत्रप्रिय शांतो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम सोडपुत्रप्रिय शांतो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम सोडपुत्रप्रिय शांतो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन रमानाथो महीभर्ता मधुर पुरुषोत्तम सोडपुत्रप्रिय शांतो ब्रह्मादीनां वरप्रद श्रीनिधि सर्वभूतानां भयकृत्भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्द गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यंकटेशो वासुदेव प्रद्युम्नोमितविक्रम संकर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च जनार्दन पद्मनाभो व्यंकटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविंदो भूपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज श्रीधर पुंडरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो भूपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो भूपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो भूपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो भूपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो भूपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृद्भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। वेङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम। सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो वेङ्कटाचलवासन। सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल। गोविन्दो गोपति कृष्णकेशवो गरुडध्वज। वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि। श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम। सोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः। श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः। अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो व्यङ्कटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम चोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो व्यङ्कटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम चोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो व्यङ्कटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम चोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। व्यङ्कटेशो वासुदेव प्रद्युम्नोमितविक्रम सङ्कर्षणो अनिरुद्धश्च शेषाद्रिपतिरेव च। जनार्दन पद्मनाभो व्यङ्कटाचलवासन सृष्टिकर्ता जगन्नाथो माधवो भक्तवत्सल गोविन्दो गोपति कृष्णकेशवो गरुडध्वज वराहो वामनश्चैव नारायण अधोक्षज। श्रीधर पुण्डरीकाक्ष सर्वदेवस्तुतो हरि श्रीनृसिंहो महासिंह सूत्रकार पुरातन। रमानाथो महीभर्ता मधुर पुरुषोत्तम चोडपुत्रप्रिय शान्तो ब्रह्मादीनां वरप्रद। श्रीनिधि सर्वभूतानां भयकृत् भयनाशनः श्रीरामो रामभद्रश्च भवबन्धैकमोचकः। भूतावासो गिरावास श्रीनिवास श्रियपतिः अच्युतानन्त गोविन्दो विष्णुर्वेङ्कटनायकः। सर्वदेवैकशरणं सर्वदेवैकदैवतं समस्तदेवकवचं सर्वदेवशिखामणि। इदं कीर्तितं यस्य विष्णोरमितेजसः त्रिकाले यः पठेन्नित्यं पापं तस्य न विद्यते। राजद्वारे पठेद्घोरे सङ्ग्रामे रिपुसङ्कटे भूतसर्पपिशाचादि भयं नास्ति कदाचन। अपुत्रो लभते पुत्रान् निर्धनो धनवान् भवेत्। रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात्। यद्यदिष्टितमं लोके तत्तत् प्राप्नोत्य संशयः। ऐश्वर्यराजसम्मानं भक्तिमुक्तिफलप्रदं विष्णोर्लोकैकसोपानं सर्वदुःखैकनाशनं सर्वैश्वर्यप्रदं नृणां सर्वमङ्गलकारकं मायावी परमानन्दं त्यक्त्वा व्यङ्कटमुत्तमं स्वामी पुष्करिणीतीरे रमया सह मोदते। कल्याणाद्भुतगात्राय कामितार्थप्रदायिने श्रीमद्वेङ्कटनाथाय श्रीनिवासाय ते नमः। वेङ्कटाद्रिसमं स्थानं ब्रह्माण्डे नास्ति किञ्चन। वेङ्कटेशसमो देवो न भूतो न भविष्यति। इति ब्रह्माण्डपुराणे ब्रह्मनारदसंवादे श्रीवेङ्कटस्तोत्रं सम्पूर्णम्।